प्रथमे क्वाड सम्मेलने नेतृणां मध्ये विहिता महत्वपूर्णा चर्चा। प्रधानमंत्री अब्रवीत् यत् क्वाड देशाः लोकतान्त्रिकमूल्यैः सम्पृक्ताः सन्ति। एते च स्वतन्त्र मुक्त समावेशि हिन्द प्रशान्त क्षेत्रस्य उत्कर्षाय प्रतिबद्धाः। वैश्विक हिताय शक्तित्वेन क्वाड उपवर्णितं मोदिना। देशे अमृत महोत्सव कार्यक्रमस्य शुभारम्भः। प्रधानमंत्री नरेंद्र मोदी अहमदाबादस्य साबरमती आश्रमात् पदयात्रायै हरितध्वजं प्रदर्शितवान्। देशस्य नैकेषु राज्येषु चापि कार्यक्रमस्य शुभारम्भः। प्रधानमंत्री नरेंद्र मोदी चतुर्थं वैश्विकायुर्वेद महोत्सवं दृश्य श्रव्य तंत्र माध्यमेन संबोधितवान्। असौ प्रावोचत् यत् वर्तमान समये आयुर्वेदस्य चिकित्सकीय पद्धतीनां वैश्विक स्तरे लोकप्रिय विधानस्य आवश्यकता विद्यते। महोत्सवस्योद्देश्यः आयुर्वेद विषये वैश्विक चर्चा वर्तते। भारत चीनमन्तरा पश्चिमी क्षेत्रे वास्तविक नियंत्रण रेखायां स्थितेः समीक्षा। द्वयोर्देशयोः मध्ये समन्वय स्थापनाय चर्चा। पश्चिम बंगाले नंदीग्रामात् भाजपा नेतुः शुवेन्दु अधिकारी वर्यस्य नामांकनानन्तरं राजनीतिकतापः प्रवर्धतेतराम्। अवधेयास्पदमिदं यत् मुख्यमंत्री ममता बनर्जी अपि अस्मिन्नेव वासनात् नामांकनं कारितवती। भारतीयान्तरिक्षानुसन्धान संघटनेन शुक्रवासरे श्रीहरिकोटा स्थिते परीक्षणकेन्द्रे श्रव्योपग्रहस्य परीक्षणं कृतम्। उपग्रहोऽयं न्यूट्रल विंड प्लाज्मा डायनामिक्स इत्यादि विषयेषु व्यावहारिक भिन्नतानाम् अध्ययनं विधास्यति। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अब्रवीत् यत् क्वाड देशाः लोकतान्त्रिक मूल्यैः सम्पृक्ताः सन्ति। एते च स्वतन्त्र मुक्त समावेशी हिन्द प्रशान्त क्षेत्रस्य उत्कर्षाय प्रतिबद्धाः वर्तन्ते। असौ क्वाड नेतॄणां प्रथमम् अन्तर्जालाधृतम् उपवेशनं सम्बोधयिष्यति स्म। श्री मोदी प्रत्यपादयत् यत् वयं भारत प्रशान्त क्षेत्रे समावेशी लोकतान्त्रिकं च विकासं कामयामहे। लोकतान्त्रिक मूल्यैश्च बद्धाः स्मः वयम्। सममेव प्रधानमन्त्रिणा क्वाड विश्व कल्याणस्य शक्तित्वेन उपवर्णितम्। President Biden, Prime Minister Morrison and Prime Minister Suga. It is good to be among the friends. I thank President Biden for this initiative. Excellencies, we are united by our democratic values and our commitment to a free, open and inclusive Indo-Pacific. Our agenda today, covering areas like vaccines, climate change and emerging technologies, make the Quad a force for global good. I see this positive vision as an extension of India's ancient philosophy of Vasudhaiva Kutumbakam, which regards the world as one family. We will work together closer than ever before for advancing our shared values and promoting a secure, stable and prosperous Indo-Pacific. Today's summit meeting shows that Quad has come of age. It will now remain an important pillar of stability in the region. Thank you.
अत्र शिखरोपवेशने अमेरिकीयः राष्ट्रपतिः जो बाइडेन, ऑस्ट्रेलियायाः प्रधानमन्त्री स्कॉट मॉरिसन, जापान प्रधानमन्त्री योशिहिदे सुगा सन्निभाः प्रमुखाः भागं भजन्ति। अवधेयं यत् मन्त्रणायां सर्वैः अपि नेतृभिः स्वतन्त्रमुक्तसमावेशी हिन्द प्रशान्तक्षेत्रं विनिर्मातुं बलं प्रदत्तम्। शिखर सम्मेलनं सम्बोधयन् अमेरिकीयः राष्ट्रपतिः प्रावोचत् यत् भविष्याय मुक्त हिन्द प्रशान्तक्षेत्रं विद्यते महत्त्वपूर्णम्। निज संबोधनस्य आरम्भं नमस्ते इति शब्देन कुर्वन् ऑस्ट्रेलियायाः प्रधानमन्त्री स्कॉट मॉरिसन हिन्द प्रशान्तक्षेत्राय उपवेशनं नवोदयत्वेन वर्णितवान्। क्वाड नेतॄणां प्रथम चतुर्भुज कार्ययोजना सम्मेलन विषये विदेश सचिवेन कथितं यत् प्रधानमन्त्री नरेन्द्र मोदी विशेषत्वेन प्रतिपादितवान् यत् क्वाड इत्येतस्य विश्वकल्याणाय एका सहभागिता वर्तते। अपि च चत्वारोऽपि देशाः मुक्त स्वतंत्र समावेशी हिन्द प्रशान्तमभिलक्ष्य स्वीय प्रतिबद्धतां ज्ञापितवन्तः। सः उक्तवान् यत् विभिन्न देशेषु भारतस्य सूच्यौषध वितरणाभियानं नेतृभिः प्रशंसितम्। Summit saw the Quad leaders adopt a positive agenda and vision, focusing on contemporary issues such as vaccines, climate change and emerging technologies. Prime Minister said at the summit today that he saw this positive vision as an extension of our ancient philosophy of Vasudhaiva Kutumbakam, which, as you know, regards the world as one family. At the summit, the leaders sought to strengthen the moorings for peace, stability and well-being among the people of the Indo-Pacific and in the global community. क्वाड देशानां प्रथमम् उच्चस्तरीयोपवेशनानन्तरम् अमेरिकीयेण राष्ट्रीय सुरक्षा परामर्शदात्रा जैक सलिवन वर्येण प्रोक्तं यदधुना अमेरिका, जापान, ऑस्ट्रेलिया, भारतदेशाः वर्षेऽस्मिन् पुनर्मेलिष्यन्ति। अमुना निगदितं यत् शुक्रवासरे अमेरिकीय राष्ट्रपतिः जो बाइडेनः, ऑस्ट्रेलियायाः प्रधानमन्त्री स्कॉट मॉरिसन, जापानस्य प्रधानमन्त्री योशिहिदे सुगा, भारतीय प्रधानमन्त्री श्री नरेन्द्र मोदी च चीनदेशात् आगतानां प्रत्यावाहनानां विषये चर्चा अकृण्वन्। सम्पूर्णेऽपि देशे आजादी के अमृत महोत्सव सम्बद्धस्य कार्यक्रमस्य शुभारम्भः अभवत्। प्रधानमन्त्री नरेन्द्र मोदी अहमदाबादे मुख्यं कार्यक्रमं समारभत। अवधेयमस्ति यत् अयं महोत्सवः स्वतन्त्रतायाः 75 वर्षपूर्तिमुपलक्ष्य समायोज्यते। अत्रावसरे प्रधानमन्त्रिणा युवानः प्रोक्ताः यत् ते देशस्य स्वाधीनतासङ्ग्रामे हुतिङ्गतेभ्यः अभिप्रेरिताः भवन्तु। युगपदेव अमुना आत्मनिर्भर भारतस्य मार्गम् आश्रयितुं युवानः समाहूताः। ध्यास्पदमस्ति यत् 12,2000तमे वर्षे देशः स्वतन्त्रतायाः 75 वर्षं प्रपूरयिष्यति। स्वाधीनता संग्रामस्य इतिहासे एकः अन्योपि दिनाङ्कः महत्त्वपूर्णः विद्यते, यो हि विगतशताब्दस्य 30तमे वर्षे मार्च 12 इत्यस्ति, यदा स्वतन्त्रतायाः नायकेषु अन्यतमः महात्मा गान्धी नमक सत्याग्रहं समारब्धवान्। एतादृक् ऐतिहासिके अवसरे भारतेन समारब्धः अस्ति अमृत महोत्सवः। अत्र महोत्सवे अहमदाबादे प्रधानमन्त्री एकं वेब फलकमपि आरब्धवान्। श्रीमोदी अवदत् यत् अयम् उत्सवः भविष्ये इतिहासस्य गौरवं ख्यापयिष्यति, देशस्य प्रगतिं च गौरवान्वितं करिष्यति। अमरता की ओर बढ़े। मृत्यो मृक्षीय मामृता। हम दुख, कष्ट, क्लेश और विनाश से निकलकर अमृत की तरफ बढ़ें, अमरता की ओर बढ़ें। आजादी का अमृत महोत्सव यानी आजादी की ऊर्जा का अमृत। मृत्यो मृक्षीय मामृता। हम दुख, कष्ट, क्लेश और विनाश से निकलकर अमृत की तरफ बढ़ें, अमरता की ओर बढ़ें। आजादी का अमृत महोत्सव यानी आजादी की ऊर्जा। स्वतन्त्रतायाः 75तमं वर्षमुपलक्ष्य दिल्ली सर्वकारः अपि 75 सप्ताहं यावत् उत्सवं समायोक्ष्यति। गतदिने
कन्नाट प्लेस स्थलस्य सेंट्रल पार्क इति केन्द्रीय उद्याने एतत् कार्यक्रमस्य शुभारम्भः विहितः। उत्सवस्य शुभारम्भं मुख्यमंत्री अरविंद केजरीवालः व्यदधात्। महोत्सवस्थलं ध्वजैः सुसज्जितमासीत्। पूर्वतः पश्चिमं यावत् उत्तरतः दक्षिणं यावत् देशे राज्यानि अमृत महोत्सव कार्यक्रमस्य शुभारम्भम् अकुर्वन्। अत्रान्तरे विविध कार्यक्रमाः आयोजिताः। कुत्रचित् पदयात्रा, क्वचित् च जनसभाः समायोजिताः। अत्र स्वतन्त्रतायै वीरङ्गताः नायकाः संस्मृताः। एकतः प्रधानमन्त्री नरेन्द्र मोदी गुजरात राज्यात् कार्यक्रमस्य नेतृत्वं व्यदधात्। तत्रैव राज्येषु मुख्यमन्त्रिणः गणमान्याः उत्साहेन देशभक्तिभावनया च कार्यक्रमे सम्मिलिताः अभूवन्। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः, मध्यप्रदेशस्य मुख्यमंत्री शिवराज सिंह चौहानः, राजस्थानस्य मुख्यमंत्री अशोक गहलोतः, दक्षिणराज्यस्य तेलंगानायाः मुख्यमंत्री केसीआर रावः एते सर्वे एव कार्यक्रमे सहभागम् अकुर्वन्। प्रधानमंत्री नरेन्द्र मोदी चतुर्थ वैश्विकायुर्वेद महोत्सवं दृश्यश्रव्यतन्त्रमाध्यमेन सम्बोधितवान्। मार्च मासस्य 29 तारिकायां पर्यन्तं प्रचाल्यमानस्य अस्य महोत्सवस्य उद्देश्यः आयुर्वेद विषयोपरि वैश्विकचर्चा वर्तते। सम्मेलने कोविड-19 आविश्वम् आयुर्वेदस्य प्रासंगिकता, प्रतिरोधकक्षमता संवर्धनाय च अस्य महत्त्वादिविषयेषु चर्चा भविष्यति। प्रधानमन्त्रिणा भणितं यत् वर्तमानसमये आयुर्वेदस्य चिकित्सकीय पद्धतीनां वैश्विकस्तरे लोकप्रियविधानस्य आवश्यकता विद्यते। It takes care of many aspects. It ensures good health and long life. Ayurveda could rightly be described as a holistic human science. The current situation presents a right time for Ayurveda and traditional medicines to become even more popular globally. There is growing interest towards them. The world is seeing how modern and traditional medicines both are important to further wellness. प्रधानमंत्री श्री मोदी आयुर्वेदस्य क्षेत्रे गहनशोधस्य आवश्यकता सबलं प्रतिपादितवान्। प्रशासनं देशे स्वस्थता संबद्ध पर्यटनं संवर्धनाय कार्यरतं वर्तते। अस्मिन्नेव क्रमे प्रधानमंत्री विश्वस्मिन्नपि विश्वे स्वस्थतायै भारतागमनाय अध्यर्थितवान्। भारत-चीनमन्तरा पश्चिमी क्षेत्रे वास्तविक नियन्त्रणरेखायां स्थितेः समीक्षा विहिता। द्वयोर्देशयोर्मध्ये समन्वय स्थापनाय 21तमा चर्चा सम्पन्ना। मन्त्रणावधौ वास्तविक नियन्त्रणरेखायाम् अनुभूय मानेषु प्रकरणेषु व्यापकचर्चा अभूत्। देशद्वयं दिशानि निर्देशानुरूपं कार्यचरणाय सहमतं जातम्। पश्चिमबंगाले नन्दीग्रामात् भाजपा नेतुः शुवेन्दु अधिकारी वर्यस्य नामाङ्कनानन्तरं राजनीतिकतापः प्रवर्धतेतराम्। अवधेयास्पदमिदं यत् मुख्यमंत्री ममता बनर्जी अपि अस्मिन्नेव वासनात् नामाङ्कनं कारितवती। स्वीय प्रतिद्वन्द्वी ममता बनर्जिनम् आक्षेपयता शुवेन्दु अधिकारिणा प्रोक्तं यत् केवलं निर्वाचनसमये एव ममता बनर्जी नन्दीग्राम विषये चिन्तयति। इसरो इति भारतीयान्तरिक्षानुसन्धानसंघटनेन शुक्रवासरे श्रीहरिकोटा स्थिते परीक्षणकेन्द्रे श्रव्योपग्रहस्य परीक्षणं कृतम्। उपग्रहोऽयं न्यूट्रल विंड, प्लाज्मा डायनामिक्स इत्यादि विषयेषु व्यावहारिकभिन्नतानाम् अध्ययनं विधास्यति। अस्य नाम साउंडिंग रॉकेट वर्तते। प्रियाः वीक्षकाः, भवतां समेषां प्रियङ्करस्य वार्तावली कार्यक्रमस्य प्रसारणं नवीनतायुतं ज्ञानविज्ञानयुतं च समादाय भवतां पुरतः अद्य सायं 6 वादने प्रसारयिष्यते डीडी न्यूज़ इत्यत्र। अस्य च पुनः प्रसारणं रविवासरे प्रातः 7:30 वादने भविष्यति। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनरुपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।
आप देख रहे हैं डीडी कश्मीर, एहसास कश्मीर का।